अत्र अस्य ग्रन्थस्य किमपि व्याख्यानं नास्ति, पुनश्च तथा अयं ग्रन्थः सुबोधः नास्ति। यथा वयं काव्येषु वदामः, तत्र कालिदासस्य काव्यं द्राक्षापाकसदृशं, भारवीकाव्यं तु नारिकेलपाकसदृशमिति काव्यज्ञाः वदन्ति। अयं ग्रन्थः तथा द्राक्षापाकसदृशः नास्ति। यथा नारिकेलफलं स्वीकृत्य तस्य भञ्जनं कृत्वा तत्र अन्तः विद्यमानं प्राप्तव्यं श्रमपूर्वकं, तद्वत् अत्रापि अत्यन्तं सूक्ष्मेक्षिकया एकैकः श्लोकः पठनीयः। मया वस्तुतः सर्वेपि श्लोकाः न अवगताः, तथा सुलभतया श्लोकाः अवगताः न भवन्ति। प्रत्येकं श्लोकः व्याख्यानम् अपेक्षते। नाम कश्चन विद्वान्, अहम् आशासे कश्चन विद्वान् आगामि काले अस्य व्याख्यानं करोति चेत् बहु उत्तमं भवति। यावदवगतं यावत् मया पठितं तावदेव भवतां पुरस्तात् मया निवेद्यते। अतः मया सर्वेपि श्लोकाः अत्र न व्याख्यायन्ते। केचन मुख्याः विषयाः, विशिष्य शब्दाः, तत्रापि तेषां शब्दानाम् उपनिषद्भिः सह सम्बन्धः, अस्मिन् विषये मया किञ्चिदुच्यते। प्रथमतः अस्य अनुवाकस्य नाम भवति परात्परानुवाकः। मया चिन्तितं परात्पर इति शब्दः अत्र किमर्थं स्थापितः, किम् अस्य मूलं भवितुमर्हति इति। यदि उपनिषत्सु पश्यामः, नैकत्र परात्परशब्दः प्रयुक्तो दृश्यते। यथा परशब्दः वर्तते, परात्परशब्दोऽपि वर्तते। परशब्दस्य भूयान् प्रयोगः अस्ति, परात्परशब्दस्यापि वर्तते। तत्र मुण्डकोपनिषदि वयं शृणुमः, दिव्यो ह्यमूर्तः पुरुषः स बाह्याभ्यन्तरो ह्यजः अप्राणो ह्यमनः शुभ्रः ह्यक्षरात् परतः परः इति वर्तते। मुण्डकोपनिषदि अक्षरं ब्रह्म निरूपितं, किन्तु तत्र अक्षरशब्देन क्वचित् अव्याकृतं माया इत्यादि शब्दैः या मूलप्रकृतिः अभिधीयते, सापि अक्षरशब्देन उच्यते। अक्षरात् परतः परः, परतः अक्षरात् परः इति अन्वयः। तत्र तु अक्षरम् अव्याकृतं माया स्वविकारापेक्षया इदं परं भवति। अस्मादपि अव्याकृतात् अक्षरात् परमात्मा परो भवति। अतः परात् परः, परतः पंचमी, परात् परः इति अर्थः तत्र विवक्षितः। तत्र परात् परः इति भवति, तथैव परस्मात् परः इत्यपि भवितुमर्हति प्रयोगः। यतः परशब्दः पूर्वादिभ्यो नवभ्यो वा इति सूत्रेण परस्मात् अनन्तरं परात् इति विकल्पः वर्तते। तेन परस्मात् परः, परात् परः इति उभयमपि साधु भवति। एवञ्च मुण्डकोपनिषदि अयं शब्दः श्रुतः। एवं परात् परं पुरुषमुपैति दिव्यम् इति वर्तते प्रश्नोपनिषदि। परात् परं पुरुषमुपैति दिव्यम्। एवं किमर्थं परात् परम् इति उच्यते इति विचार्यमाणे, लोके परशब्देन उत्कृष्टानि अनेकानि वस्तूनि सन्ति, अथवा अनेके पुरुषाः सन्ति। तेषाम् अपेक्षया अपि अयं सर्वापेक्षया उत्कृष्टः, सर्वोत्कृष्टः इति शास्त्रे वक्तव्यमस्ति। लोके राजानः अथवा वेदे इन्द्र यम अग्नि वरुण प्रभृतयः, किञ्चित् उपनिषदम् आगच्छामश्चेत् विराट् हिरण्यगर्भः इत्येवं एते परशब्देन उच्यन्ते। परमात्मा तु एतेभ्यः सर्वेभ्योऽपि परः, अतः परपरः इत्युक्तम्। एवं प्रश्नोपनिषदि एव अन्यत्र स परात् परं पुरुषयं पुरुषमीक्षते इति वाक्यमस्ति। परात् परं पुरुषयं पुरुषमीक्षते।
तत्र परात् परः परः कः पञ्चम्यन्त परशब्देन कः उच्यते हिरण्यगर्भः हिरण्यगर्भः अस्य लोकस्य आदिमः जीवः सः परमेश्वरात् आज्ञप्तः बहुविधां सृष्टिं करोति अतः इतरजीवापेक्षया सः परो वर्तते तस्मादपि परः अयं परमात्मा अतः परात् हिरण्यगर्भात् परं परमात्मानम् इति तत्र प्रश्नोपनिषदि अर्थः विवक्षितः एवं तत्र तत्र उपनिषत्सु परात्पर शब्दस्य प्रयोगः अस्ति अत्र मधुसूदनवर्यैः यदा श्लोकाः विरचिताः अथवा ग्रन्थः प्रणीतः इदम् अवगन्तुं शक्यते उपनिषद्वाक्यानि बहूनि तेषां मुखे एव सन्ति तैः श्लोकेषु यानि पदानि प्रयुज्यन्ते तानि पदानि प्रायः उपनिषत्सु विद्यमानान्येव पदानि अपेक्षानुसारं तानि तानि पदानि श्लोके तैः आनीतानि अत एव इदानीं परात् परः पुरुषः परः यज्ञः विराट् इत्येवं बहवः शब्दाः उपनिषत्सु विद्यमाना एव सन्ति अनन्तरम् अन्यः विशेषः अत्र मया लक्षितः तैः विभागः क्रियते सर्वत्रापि पुरुषाणां विभागः अथवा सृष्टीनां विभागः पदार्थानां विभागः विभागपूर्वकं परात्परं निरूपयन्ति तत्र एवं रीत्या आत्मनि विभागः कुतः कृतः कर्तुं शक्यो वा किमेतत् युज्यते वा इति अस्माभिः विचार्यमाणे एवं रीत्या विभागः शास्त्रे अवश्यं वर्तते श्रुतौ स्मृतौ पुराणे महाभारते एवं अन्यत्रापि तत्र विष्णुपुराणे कश्चन श्लोकः वर्तते एवमेव आत्मनः विभागः तत्र कृतः अस्ति तत्र भूतात्मा इन्द्रियात्मा इत्यादि शब्दाः आत्मनि प्रयुक्ताः कर्मात्मा परमात्मा इति शब्दद्वयं वर्तते तत्र परमात्मा नाम परमात्मा ब्रह्मैव कर्मात्मा इति शब्देन जीवः विवक्षितः एवं आत्मनः विभागः भूतात्मा चेन्द्रियात्मा च प्रधानात्मा तथा भवान् आत्मा च परमात्मा च त्वमेकः पञ्चधा स्थितः इति परमात्मानमुद्दिश्य श्लोकः तत्र प्रणीतः पुनः वेदान्तग्रन्थेष्वपि मया प्रायः वेदान्तम् आश्रित्यैव अत्र उपस्थापनं क्रियते वेदान्तग्रन्थेषु आत्मनः विभागः अनेकधा कृतो दृश्यते तत्र तत्र विशिष्य विद्यारण्यमुनिभिः 15 इति ग्रन्थः विरचितः तत्र तैः जीवः ईशः विशुद्धाचित् इति काचित् प्रक्रिया वर्तते शास्त्रे प्राधान्येन आत्मा त्रिविधः जीवः ईश्वरः विशुद्धं चैतन्यम् इति विद्यारण्यमुनिभिः इतोपि अन्या प्रक्रिया आश्रिता कूटस्थो ब्रह्मजीवेशौ इत्येवं चित् चतुर्विधा आत्मनः विभागः कूटस्थः ब्रह्म जीवः एवं ईश्वरः तत्र तैः दृष्टान्तोऽपि उच्यते विस्तरेण वर्णनमपि कृतम् अनन्तरं सूत्रात्मा चित् अंतर्यामी सूत्रात्मा विराट् इति आत्मा चतुर्विधः इति तत्रैव ग्रन्थे अन्यत् निरूपणमपि वर्तते एवं विचार्यमाणे तत्तदवस्थाभेदेन आत्मनः नाम भिद्यते इति अस्माभिः प्राचीनपरम्परा द्रष्टुं शक्यते विशिष्य यत्र वयं 15 ग्रन्थं पश्यामः तत्र तैः चित् अंतर्यामी सूत्रात्मा विराट् इति 4 शब्दः प्रयुक्ताः तत्र
एवं ते वदन्ति स्वतश्चिदन्तर्यामी तु मायावी सूक्ष्मसृष्टितः सूत्रात्मा स्थूलसृष्ट्यैष विराट् इत्युच्यते परः। अत्र किं कृतं? सृष्टिकाले अवस्थाभेदम् आलक्ष्य विभागः कृतः। प्रथमतः एकः आत्मा भवति चित्, कमपि उपाधिं विना विद्यमानं चैतन्यं चित्। अनन्तरम् अंतर्यामी तु मायावी, यदा परमात्मा मायारूप उपाधिना सहितो भवति तदा सः अंतर्यामी इत्युच्यते। सूक्ष्मसृष्टितः सूत्रात्मा, सृष्टिकाले आदौ सूक्ष्मप्रपञ्चस्य सृष्टिः अनन्तरं स्थूलप्रपञ्चस्य। सूक्ष्मप्रपञ्चं यदा सृजति तदा परमात्मनः नाम सूत्रात्मा। अग्रे गत्वा स्थूलसृष्ट्यैष विराट् इत्युच्यते परः। यदा स्थूलसृष्टिं करोति तदा विराट् इति नाम। इदं किमर्थं मया उक्तम्? अवस्थाभेदम् आलक्ष्य आत्मनः विभागः प्राचीनग्रन्थेषु कृतो दृश्यते। अतः अस्मिन्नपि ग्रन्थे परात्परानुवाके अवस्थाभेदेन आत्मनः भेदः प्रदर्शितः। केचन श्लोकाः एव मया स्पृश्यन्ते। आदौ एव अयं विषयः अस्ति। आदिसृष्टिः, सृष्टेः पञ्चधा विभागः वर्तते। आदिसृष्टिः, परासृष्टिः, भूतसृष्टिः, उत्तरासृष्टिः, अनुग्रहसृष्टिश्च। एतदर्थं तत्र ग्रन्थे श्लोकाः एवं सन्ति। आदिसृष्टिः, परासृष्टिः, भूतसृष्टिस्तथोत्तरा, अनुग्रहश्चेति भेदात् सृष्टयः पञ्चदोदिताः। पंच अवस्था भेदेन आत्मनः पंच नामानि भवन्ति। आदिसृष्टौ यदा आदिसृष्टिः भवति तदा परात्परः इति, परासृष्टिः तदा पुरुषः इति, भूतसृष्टिः तदा पुरम् इति, अनन्तरम् उत्तरासृष्टिः यज्ञः, अनुग्रहसृष्टिः विराट्। अयं विशेषः अत्र द्रष्टुं शक्यते। एवं विभागे क्रियमाणे न केवलं चैतन्यरूपम् अर्थं मनसि निधाय अयं विभागः न कृतः। परात्परः, पुरुषः, पुरं, यज्ञः, विराट्। तत्र वयं पश्यामः पुरं यज्ञः इति एतद्वयम् अचेतनं वस्तु। किन्तु एवं पञ्चधा विभागः कुतः कृतः इति चेत् चेतनात्मकम् इदं विश्वं सर्वं ब्रह्मैव। ब्रह्मैव अस्य चेतन अचेतन रूपस्य प्रपञ्चस्य तत्त्वम्। मधुसूदनवर्याणाम् अस्मिन् ग्रन्थे एवं श्लोकाः यदा अवलोक्यन्ते बहुत्र छान्दोग्योपनिषदः, तत्रापि विशिष्य बृहदारण्यकोपनिषदः वाक्यानि अर्थतः पुनः पुनः आयान्ति। छान्दोग्योपनिषद् एवम् उच्यते, ऐतदात्म्यमिदं सर्वम्। इदं विश्वम् अथवा अयं प्रपञ्चः यः वर्तते सः चेतन अचेतनात्मकः, चेतनः जीवः, अचेतनः भूतभौतिकरूपः। अयं सर्वोऽपि परमात्मनः एव रूपः। अस्य सर्वस्यापि सः आत्मा भवति। पूर्वस्मिन् व्याख्याने भवद्भिः श्रुतं स्यात्, एकं छान्दोग्यवाक्यं तत्र पठितमासीत्। तस्मिन् वाक्ये एवमासीत्, तत् सर्वं खल्विदं ब्रह्म एकमेवाद्वितीयकम् ऐतदात्म्यमिदं सर्वम् इति च ब्राह्मणा विदुः। ऐतदात्म्यमिदं सर्वम् इति छान्दोग्योपनिषदि वर्तते। अतः चेतनं वा भवतु अचेतनं वा सर्वस्यापि आत्मा परमात्मा भवति। आत्मा परमात्मा भवति। आत्मशब्दस्य तत्त्वं सारः जीवात् भूतम् इत्यर्थः। एवञ्च जीवः वा भवतु अचेतनं भूतभौतिक वस्तु वा भवतु, तस्य आत्मा परमात्मा। अनन्तरं ग्रन्थे विभागः आरब्धः वर्तते। तत्र चतुष्टयमिदं सर्वम् इति विश्वपराश्रुतिः, इदं हि विश्वं पुरुषः पुरं यज्ञो विराडिति इति
ब्रह्मणः चतुष्पात्वम् उक्तम्। ब्रह्म चतुष्पात् इति उपनिषत्सु वर्तते। तत्र छान्दोग्योपनिषदि अस्ति, एवं माण्डूक्योपनिषदि सोऽयमात्मा चतुष्पात् इति वर्तते। सोऽयमात्मा चतुष्पात् इत्युक्तौ जागृत् स्वप्न सुषुप्त्यभिमानिनः त्रयः आत्मानः। जागृतवस्थाभिमानी विश्वः, अनन्तरं स्वप्नावस्थाभिमानी तैजसः, सुषुप्त्यवस्थाभिमानी प्राज्ञः, अनन्तरम् एतासाम् अवस्थानां सम्बन्धं विना यः तिष्ठति सः तुरीयः। इत्येवम् आत्मनः चतुष्पात्वम् उपनिषत्सु प्रतिपादितम्। अत्रापि आत्मनः चतुष्पात्वं कृतम् अस्माभिः द्रष्टुं शक्यते। इदं हि विश्वं पुरुषः, पुरं, यज्ञः, विराट् इति इदं विश्वं चतुर्विधम् इत्युक्त्वा अग्रिमश्लोके सर्वं पुरुष एवेदं पुरं वा पुरुषाश्रितं सर्वं पुराश्रितो यज्ञः सर्वं यज्ञाश्रितो विराट् इति वर्तते। अत्र किमुच्यते? पुरुषः, पुरुषः जीवः। वस्तुतः वेदान्ते आत्मनि अर्थात जीवे एवं परमात्मनि उभयत्रापि पुरुषशब्दः प्रयुज्यते। यथा पुरुषान् न परं किञ्चित् सा काष्ठा सा परागतिः इति कठोपनिषदि अस्ति। किन्तु लोके अथवा पुराणेषु अन्यत्र बहुषु ग्रन्थेषु वयं पश्यामः जीवेपि पुरुषशब्दः प्रयुक्तो दृश्यते। अतः अत्रापि पुरुषशब्देन कः उच्यते इत्युक्तौ जीवः। तत्र औचित्यमपि अस्ति। पुरिषेते इति पुरुषः इति पुरुषशब्दस्य प्रसिद्धं निर्वचनम्। अन्यान्यपि निर्वचनानि भवन्ति। पूर्णम् अनेन सर्वम् इति पुरुषः, पूर्णाः भूरादयो लोकाः अनेन इति पुरुषः इत्यपि व्युत्पत्तिद्वयम्। अथवा पूर्णत्वात् पुरुषः, पूर्णमतः पूर्णमिदं पूर्णत्वात् पुरुषः इत्यपि पुरुषशब्दस्य व्युत्पत्तिः। अत्र जीवः इत्यर्थः स्वीकरणीयः इति भाति। वस्तुतः अत्र इदमित्थम् अस्य श्लोकस्य अयमेव अर्थः, अस्य पदस्य अयमेव अर्थः इति वक्तुं तथा सुलभं नास्ति। यत् मया अवगतं तद् मया उच्यमानं वर्तते। कदाचित् तत्र शोधनमपि भवितुमर्हति। सर्वं पुरुष एवेदं, पुरुष एवेदं सर्वं, वयं पुरुषसूक्ते इदं पश्यामः। पुरुष एवेदं सर्वं, पुरुष एवेदं विश्वम् इति उभयताप्यस्ति। पुरं वा पुरुषाश्रितम् इदं निर्वचनं दर्शितं। पुरिषेति, पुरस्य शरीरस्य सम्बन्धः वर्तते इति कारणादेव पुरुषः इत्युच्यते। अतः पुरुषः कुत्र अस्ति इत्युक्तौ पुरे अस्ति, शरीरे वर्तते। अत एव शरीरी इत्यस्य नाम, देही इत्यस्य नाम। सर्वं पुराश्रितो यज्ञः इति अग्रे अस्ति। अस्य अर्थः कः? इदं शरीरं कथम् आगतम्? पुरुषस्य इदं यदिदं पुरं वर्तते शरीरम्, इदं कथम् आगतम्? तत्र उच्यते स्वस्य कर्मणः एव इदं फलं वर्तते। सर्वस्यापि यस्य कस्यचित् वा पुरुषस्य जीवस्य यदिदं पुरं वर्तते इदं तस्यैव जीवस्य कर्मणः फलभूतम्। छान्दोग्योपनिषदि इदं विस्तरेण उक्तमस्ति। नूतनस्य शरीरस्य उत्पत्तिः कथं भवति? एकः जीवः उत्पद्यते शरीरं स्वीकृत्य इत्युक्तौ तस्य शरीरस्य उत्पत्तिः कथं भवति इति विस्तरेण उक्तं। तत्र उक्तं संक्षेपेण वदामश्चेत् पञ्च अग्निषु अयं पुरुषः सञ्चरति, आत्मा सञ्चरति। द्युपर्जन्य पृथिवी पुरुष योषित्सु, अर्थात् द्युलोकः, पर्जन्यः, द्युपर्जन्य पुरुषः, द्युपर्जन्य पुरुष योषित्। एकं मया त्यक्तं, द्यु पृथिवी, पृथिवी त्यक्तमिति भाति। द्युपर्जन्य पृथिवी पुरुष योषितः, एते पञ्च अग्नयः। अतः इतः गतः पुरुषः देहं त्यक्त्वा, अर्थात् स्थूलदेहं त्यक्त्वा गतः पुरुषः द्युलोकं गच्छति।
अनन्तरं वृष्टिद्वारा इमं लोकम् आयाति, इमं लोकम् आगत्य तत्र धान्यादिषु प्रविशति, अनन्तरं धान्यं यः भुङ्क्ते पुरुषः तस्य शरीरं प्रविशति, ततः परं यदा पुरुषः स्त्रिया संयुज्यते तदा पुरुषः स्त्रियः शरीरम् आगच्छति, अनन्तरं तस्य तत्र नवमासानन्तरं भूमौ जन्म। एवञ्च मूलं किं वर्तते इत्युक्तौ पूर्वस्मिन् जन्मनि यत् कर्म कृतं, यज्ञादिकं कर्म कृतं, कर्मसु यज्ञः प्रधानं भवति, अतः यज्ञादिकं यत् कर्म कृतं वर्तते अनेन जीवेन, तत्कर्म आश्रित्य अयं जीवः पुनः इदं शरीरं प्राप्नोति, अर्थात् नूतनं शरीरं प्राप्नोति। अतः सर्वं पुराश्रितो यज्ञः, सर्वं यज्ञाश्रितो विराट्। वयं गीतायां पश्यामः कथं यज्ञकर्मणः अनुष्ठानम् इति तत्र विस्तरेण उक्तं। ब्रह्माक्षर कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवम्। ब्रह्म इत्युक्तौ तत्र वेदः इत्यर्थः। तच्च ब्रह्म अथवा सः वेदः परमात्मनः उत्पन्नः, अतः सर्वं यज्ञाश्रितो विराट्। अत्र अपरोपि विशेषः एतेषाम् अग्रिमश्लोकेषु सा अर्थः उक्तः अस्ति, परस्परं सम्बन्धः वर्तते। सापेक्षमिदं सर्वं पुरुषः यज्ञं करोति, अर्थात् यज्ञादिकं कर्म करोति, कर्म कृत्वा तस्य फलरूपेण पुनः नूतनं शरीरं प्राप्नोति, तत्र पुनः यज्ञं करोति, यज्ञादिकं कर्म करोति, नूतनं शरीरं प्राप्नोति। अतः अस्य एवं विधायाः सृष्टेः सर्वस्याः अपि सः कर्ता वर्तते परात् परः। तदेव अग्रिमश्लोके परात् परस्यात् पुरुषः, पुरुषो विकृतः पुरं, पुरमेवाहुतं यज्ञः, यज्ञैर्यज्ञः पुरो विराट्, ससीम एव सर्वोऽपि विराट् एकैक इष्यते। अत्र अयमर्थः उच्यते, एते जीवाः सर्वेपि परिच्छिन्नाः सन्ति। अस्य कोऽर्थः, स्वतः जीवः स्वस्वरूपेण परमात्मस्वरूपेण अपरिच्छिन्नः अस्ति, तथापि मायायोगात् सः परिच्छिन्नो जातः। मायायोगात् देहं प्राप्नोति, अतः परिच्छिन्नो जातः। स एव उच्यते ससीमः, परिच्छिन्नः जातः जीवः। सर्वेपि जीवाः एवं मायायोगात् परिच्छिन्नाः जाताः, तर्हि अपरिच्छिन्नः कः इत्युक्तौ परात्परः। परात्परः इति शब्देन तर्हि इदानीं सविशेषः स्वीकर्तव्यो वा निर्विशेषो वा इत्युक्तौ, यद्यपि परात्परः सविशेषो भवति, किन्तु सविशेषः सन्नपि सः निर्विशेष इव। अयमर्थः अनेकेषु श्लोकेषु द्रष्टुं शक्यः। सविशेष सन्नपि निर्विशेषः इत्यस्य कोऽर्थः इति चेत्, परमात्मा वस्तुतः निर्विशेषः, उपाधियोगात् सविशेषो भवति। यदा सविशेषः तदानीमपि निर्विशेष एव। अत्र एकम् उदाहरणं शास्त्रेषु प्रसिद्धं मया अत्र प्रदर्श्यते। लोहितस्फटिकः इति प्रसिद्धः दृष्टान्तः वर्तते। स्फटिकः स्वच्छो भवति, स्वच्छोऽपि सः जपाकुसुमम् इति रक्तवर्णस्य पुष्पस्य सान्निध्यात् स्फटिकः रक्तो जातः, अर्थात् रक्तो दृश्यते। किन्तु यदा जपाकुसुमयोगात् स्फटिकः रक्तो जातः, तदानीमपि सः स्वच्छ एव। यदा उपाधियोगात् अन्यः धर्मः अस्मिन् भाति, तदानीमपि उपाधिधर्मः उपाधिधर्म एव, किन्तु उपहितस्य सः धर्मः अथवा उपधेयस्य सः धर्मो न भवति। केवलं प्रतीतिमात्रं, स्फटिके लौहित्यस्य प्रतीतिमात्रं भवति, न तु स्फटिकः लोहितः। एवमेव परमात्मा मायायोगात् सविशेषः भवति चेदपि वस्तुतः सः निर्विशेष एव। एवञ्च परात्परः तर्हि कः, सविशेषः, तथापि सविशेषः न निर्विशेषात् भिन्नः। सविशेषः निर्विशेषे कल्पितः, कल्पितं वस्तु स्व अधिष्ठानात् भिन्नं न भवति।
अतः सविशेषः परात्परः निर्विशेषा न भिन्नः इति कारणेन अपरिच्छिन्नत्वमपि अस्य परात्परस्य युज्यते। अग्रे प्राग् उक्तरीत्या अनेकधा ब्रह्मणः विभागः क्रियते। अग्रिमेषु श्लोकेषु परिच्छेदभेदात् ब्रह्मणः त्रैविध्यम् इति अयं भागः आरब्धः। तत्र मया बहुविस्तारः न क्रियते, पूर्वं व्याख्याने भवद्भिः श्रुतं। पुनश्च सर्वेषाम् अर्थः अपि तथा विस्तरेण वक्तुम् अत्र कालाभावः, पुनश्च अवगमोऽपि तथा सुलभः नास्ति। केचन श्लोकाः अग्रेपि स्पृश्यन्ते। 11 श्लोकः भवति। तत्र परिच्छेदभेदात् ब्रह्मणः त्रैविध्यम् इत्युक्त्वा विश्वं विश्वेश्वरो विश्वातीत इत्यस्ति सत्त्रिधा। पूर्वार्धमस्ति रसः सर्वबलोपेतः सविशेष इति स्तुतः इति। इदम् अत्र अस्माभिः अनुवाक्ये द्रष्टुं शक्यं। मया सर्वेपि प्राक्तनाः, अर्थात् अत्र 8 अनुवाकाः सन्ति चेत् पूर्वं सर्वे अनुवाकाः मया न दृष्टाः, किन्तु अस्य परात्परानुवाकस्य पठनेन इदं ज्ञायते। रसः इत्युक्तौ निर्विशेषं चैतन्यं, यदेव शास्त्रे सत् चित् आनन्दः इति पदेन प्रसिद्धं वर्तते। वस्तुतः रसशब्दः कुत्र प्रयुज्यते? लोके अनेकेषु अर्थेषु प्रयुज्यते, किन्तु शास्त्रे आनन्दः इत्यस्मिन् अर्थे रसशब्दः प्रसिद्धः। यस्य रसस्य रसो वै सः रसं ह्येवायं लब्ध्वा नन्दी भवति इति तैत्तरीयोपनिषत्। रसः आनन्दः, आनन्दस्वरूपः आत्मा। अयम् आनन्दस्वरूपः आत्मा सर्वदा अस्ति, सर्वत्र अनुगतः अस्ति। अतः अयं सर्वत्र सामान्यरूपेण तिष्ठति। सामान्यं विशेषः इति अयं विभागः अत्र द्रष्टुं शक्यते। यथा सर्वेषु घटेषु घटत्वम् इति किञ्चित् सामान्यम् अनुगतं भवति, तद्वत् रसः सर्वत्रापि अनुगतः वर्तते। सः निर्विशेषस्य परमात्मनः धर्मः अथवा परमात्मनः स्वरूपं। सः रसः यदा बलैः युक्तः तदा सविशेषो भवति। तदानीं विश्वं विश्वेश्वरः विश्वातीत इत्यस्ति सत्त्रिधा। पूर्वस्मिन् व्याख्याने सतीशवर्यैरुक्तम् अस्य किञ्चित् व्याख्यानं करिष्यते इति, अतः अयं श्लोकः पुनः मया गृहीतः। तस्य सविशेषस्य परात्परस्य इमानि त्रीणि रूपाणि भवन्ति। विश्वं विश्वेश्वरः विश्वातीतः। इदं सर्वं त्रयं कथं भवति परमात्मा इति विचार्यमाणे विश्वम् इति शब्देन अचेतनं सर्वं गृह्यते। गीतायाम् एकः स्मरणीयः श्लोकः वर्तते, वासुदेवः सर्वम्। वासुदेवः सर्वमिति समहात्मा सुदुर्लभः। वासुदेवः सर्वम्, इदं सर्वं वासुदेव एव, परमात्मा एव। इदं सर्वं परमात्मा कथं भवति इति चेत् इदं सर्वं परमात्मनि कल्पितम्। परमात्मा अस्य जगतः अधिष्ठानं वर्तते। तस्मिन् अधिष्ठाने परमात्मनि इदं जगत् कल्पितम्। कल्पितं स्व अधिष्ठानं यद्वर्तते तस्मात् न भिद्यते। प्रसिद्धः दृष्टान्तः अस्ति, रज्जौ सर्पः भाति। तत्र कल्पितः वर्तते सर्पः, अधिष्ठानमस्ति रज्जु। सः कल्पितः सर्पः अधिष्ठानात् रज्जोः न भिद्यते। अतः सर्पस्य तत्त्वं किम् इति चेत् रज्जुरेव। तद्वत् अस्मिन् परात्परे परमात्मनि इदं विश्वं कल्पितम्। कल्पितत्वात् विश्वम् इदं सर्वं परमात्मैव। यथा सर्पः रज्जुरेव, तद्वत् इदं विश्वं परमात्मैव, ब्रह्मैव। अस्मिन्नेव अर्थे अनेकाः श्रुतयः सन्ति। ताः श्रुतयः अर्थतः ग्रन्थेऽपि उद्धृताः सन्ति। सर्वं खल्विदं ब्रह्म, एवं इदं सर्वं यदयमात्मा। तथा च किमर्थमिदम् उक्तं, विश्वम् इदं जगत् सर्वं,
परमात्मनि कल्पितम्, अतः परमात्मनः इदम् एकं रूपं वर्तते विश्वम्। अनन्तरं विश्वेश्वरः, अस्य प्रपञ्चस्य स्रष्टायः परमात्मा, सः न केवलम् उत्पत्तिहेतु अपि तु स्थितिहेतु लयहेतुरपि। अंच उत्पत्ति स्थिति लय हेतुः भवति परमात्मा। अतः यथा राज्यस्य राजा ईश्वरो भवति कश्चित्, तद्वदेव अस्य प्रपञ्चस्य ईश्वरः वर्तते परमात्मा। अतएव सः विश्वेश्वरः, विश्वस्य सर्वस्यापि ईश्वरः। परमात्मा इदं जगत् सृष्ट्वा अस्य जगतः स्थितिहेतुरपि भवति। यथा राज्यस्य स्थितिहेतुः कश्चित् राजा, तद्वदेव अस्य प्रपञ्चस्य राजा ईश्वरः अस्ति परमात्मा। अतः परमात्मन एव इदम् एकं रूपं विश्वेश्वरः। विश्वातीतः इति अग्रे वर्तते। विश्वं सृष्ट्वा विश्वस्य कारणं भूत्वापि परमात्मा अनेन विश्वेन अथवा प्रपञ्चेन न सम्बद्धः। सः सर्वं करोति, सर्वं तस्मिन् वर्तते, तथापि सः सर्वम् अतीत्य तिष्ठति। इदं कथं भवति इति चेत् मायया। मायारहितः केवलः परमात्मा, मायासहितः अपरः, मायासहितः सर्वं करोति, सर्वं कुर्वन्नपि सः परमात्मा सर्वम् अतीत्य तिष्ठति। यथा वयं स्वप्नं पश्यामः, स्वप्नं पश्यामश्चेदपि स्वप्ने यावन्तः पदार्थाः दृश्यन्ते कल्पिताः, ते स्वस्य तेषां दर्शनेन आत्मनि न कोऽपि विकारः जायते, न सम्बन्धः जायते। तद्वत् विश्वं सृष्ट्वा विश्वस्य कारणं भूत्वा यः अस्ति परमात्मा, सः विश्वातीतः, स एव तुरीयः इति पूर्वमुक्तं माण्डूक्योपनिषदि तुरीय इति शब्देन कथितः। एवञ्च स एव विश्वं, स एव विश्वेश्वरः, स एव वस्तुतः माया विरहितत्वेन रूपेण पश्यामश्चेत् विश्वातीतः। एवं मध्ये अनेके श्लोकाः सन्ति, ते सर्वेषाम् अत्र व्याख्यानं दुष्यकमपि वर्तते। तत्र इतोपि समयः अपेक्षितः वस्तु वर्तते प्रत्येकं श्लोकस्य व्याख्याने। अहम् उपसंहारं प्रति आगच्छामि, यतः श्लोकानाम् अर्थाः सतीश्वरैः निरूपिताः सन्ति। आपाततः वयम् इमम् अनुवाकं पश्यामश्चेत् प्रतिपदम् उपनिषद्वाक्यानाम् अर्थः अत्र आगतः अस्ति। एकैकमपि पदं, सः रसः इति पदं वा भवतु, पुरः, पुरुषः, यद्वा, आत्मन्वी इति शब्दः प्रयुक्तः अस्ति। आत्मन्वी इति पदं कथं प्रयुक्तं, कोऽस्य अप्रसिद्धस्य पदस्य अर्थः इति चेत्, तत्र बृहदारण्यकोपनिषदि प्रथमाध्याये एव सोकामयत मेध्यम् इदं स्यात् आत्मन्वी अनेन स्याम् इति एवं वर्तते। आत्मन्वी, आत्मन्वी इत्यस्य आत्मवान् इत्यर्थः। एवञ्च सः यद्यपि अप्रसिद्धः शब्दः वर्तते, किन्तु एतैः ग्रन्थकारैः प्रयुक्तः। एवम् उपनिषत्सु विद्यमानानि पदानि नद्यां प्रवाहरूपेण अत्र आगतानि सन्ति। मया तु अद्वैतदर्शनम् आलक्ष्य अस्य अर्थः उक्तः वर्तते। प्रायः मधुसूदनवर्याणामपि तात्पर्यम् अत्रैव भवति इति अहं चिन्तयामि। यतः सविशेषः निर्विशेषः इति यदा विभागः क्रियते, स्वतः परमात्मा निर्विशेषः अद्वितीयः, उपाधियोगात् सविशेषः इत्येव तेषामपि हृदि वर्तते। किन्तु भेदोऽपि निरूपणीयः वर्तते, सृष्टौ सत्यां भेदः भवत्येव। अतः उभयं द्विरूपं हि ब्रह्म अवगम्यते इति शास्त्रे वर्तते। तद्वत् अत्र सविशेष निर्विशेषभेदेन परमात्मा निरूपितः इति अहं चिन्तयामि।